येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। शरौत्रार्हन्ति चणैर्गुण्यैः महर्षिभिरहर्दिवम् गोष्ठूयमानोऽप्यगुणो विभुर्विजयतेतराम्। सनीवन्तर्धभ्रश्च दम्भुशिस्रयूर्णुभरज्ञपि सनाम् इत्यत्र ये धातवः आसन् तेषां समेषां रूपाणि प्रायेण प्रदर्शितानि ज्ञप इति धातुः अवशिष्टः वर्तते। तत्र ज्ञपधातुः ज्ञप इति कथम् इति ज्ञपि इति स्वीक्रियते। ज्ञपि इत्युक्ते ज्ञप इत्यस्य द्वेधा रूपं प्राप्तुं शक्यम्। ज्ञप इति रूपं द्वेधा प्राप्तुं शक्यम्। कथं चेत् ज्ञा इति धातुर्वर्तते। ज्ञाधातुः घटादौ वर्तते मारणतोषणनिशामनेषु ज्ञा। तत् घटादिः इति कश्चन गणः कृतः वर्तते बादौ घटचेष्टायाम् इत्यारभ्य फणगतौ इति पर्यन्ताः धातवः सन्ति। तत्र घटादयः फणान्ता मितः इति उच्यते धातुपाठे। घटादयः घटचेष्टायाम् इत्यारभ्य फणगतौ इति पर्यन्तानां धातूनां मित् संज्ञा भवति। मित् इति संज्ञा किमर्थं क्रियते? यदा उपधायाः वृद्धिः क्रियते तदा ह्रस्वविधानाय क्रियते। मितां ह्रस्वः इति भगवता पाणिनिना सूत्रं निर्मितं। स एव धातुपाठे घटादयः फणान्ता मितः इति कथयति। घटादयो मितः इति कथयति फणपर्यन्तं। फणगतौ इत्यत्र वृत्करणं क्रियते। तस्मात् तावत्पर्यन्ता धातवः मितः भवन्ति। तेषाम् उपधावृद्धौ सत्यां ह्रस्वः विधीयते। तेषामेव चिन्नमुलोर्दीर्घोऽन्यतरस्याम् इति चिनि नमु अघाटि अघटि घाटं घाटं घटं घटम् इत्यत्र चिनि नमुलि च ह्रस्वविषये दीर्घः विकल्पेन विधीयते इत्यस्ति। भवतु इदानीं ज्ञाधातुर्वर्तते। तत्र घटादिषु मारणतोषणनिशामनेषु ज्ञाकम्पने तिरहित्यं पठ्यते। मारणतोषणनिशामनेषु अर्थेषु ज्ञाधातुः यः अस्ति सः मिद्भवति इति उच्यते। तत्र इदानीं सः मारणादिषु अर्थेषु यः धातुः वर्तते ज्ञाधातुः तस्मात् निच् प्रत्ययः क्रियते। तत् प्रयोजको हेतुश्च प्रेरणार्थे हेतुमति च इति सूत्रेण निच् प्रत्ययः क्रियते। हेतुमति च
ज्ञाधातोः णिचि किम् अवशिष्टम् इ इति अवशिष्टम् अनुबन्धलोके। इदानीम् अर्ति ह्रीव् लीरि क्नुयि क्ष्माय् यातां पुङ्णौ इत्यस्ति। अतः आकारान्तः धातुर्वर्तते, तस्मात् पुगागमः भवति, ज्ञाप् इति जातम्। इदानीम् उपधायां तत्र अतोपधायः इत्यस्य प्राप्तिर्नास्ति, किन्तु उपधायां दीर्घो दृश्यते, तस्य इदानीं ह्रस्वः। मित् अयं धातुः इति कृत्वा मितां ह्रस्व इत्येवं ह्रस्वत्वं भवति। ततः किं भवति? ज्ञप् ज्ञपि इति लभ्यते अयम्। एवं प्रकारान्तरेण इत्युक्ते चुरादौ ज्ञपमिच्च इत्यस्ति। ज्ञपधातुः ज्ञपमिच्च इत्यस्य ज्ञानार्थक एव, ज्ञपमिच्च इत्यस्ति। तत्र तत् सुलभतया अस्ति, तस्मात् चुरादौ तु स्वार्थिकः णिच् भवति। सत्यापपाशरूपवीणा तूलश्लोकसेना लोमत्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच्, चुरादिभ्यः णिच् इत्यस्ति। चुरस्तेय इत्यस्ति धात्वर्थः निर्दिष्टः, तत्र स्वार्थे णिच् प्रत्ययः क्रियते। एवं तत्र ज्ञप् इत्यस्मादपि स्वार्थे णिच् प्रत्ययः अस्ति, ज्ञप् ज्ञपि इति भवति। एवञ्च भरज्ञपिसनाम् इति खलु अस्ति, तदेवन्तर्धभ्रश्चदम्बशिस्पृजोर्णभरज्ञपिसनाम् इति ज्ञपि इत्यनेन अनयोः धात्वोः करणं मारणतोषणनिशामनेषु ज्ञा जपमिच्च इति। मारणादिषु अर्थेषु यः ज्ञाधातुर्वर्तते आकारान्तः, तस्मात् णिचि हेतुमण्णिचि ह्रस्वत्वं प्राप्नोति, तदा ज्ञपीति। अथवा ज्ञपमिच्च इति साक्षात् पठितः स्वार्थिकनिजन्तः ज्ञपीति, उभयोर्ग्रहणम्। तस्मादिदानीं सन् प्रत्ययः भवति। सन् सनेवन्तर्धभ्रश्चदम्बशिस्पृजोर्णभरज्ञपिसनामित्यनेन इडागमः विकल्पेन क्रियते सनः। इडागमः भवति इति पक्षः आदौ दृश्यते, तदा इस इति जायते, सनः इडागमे सति ज्ञपि इस। इदानीं द्वित्वं क्रियते। द्वित्वे सति ज्ञप् प्रथम एकाच् भागस्य द्वित्वं इति वक्तव्यं। ज्ञप् इस् इति वक्तव्यं, परन्तु ततः पूर्वम् एवं ज्ञप् ज्ञप् इ ज्ञप् ज्ञपि इति खलु वर्तते। इति णिच् एषः। अनिडादौ अर्धार्थे निर्लोपः स्यात् इत्युक्तं, तस्मात् अनिडादित्वं नास्ति, इडादित्वं वर्तते, अतः निलोपो नास्ति। अतः इदानीं यः पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः, ततः ज अभ्यासे चर्चा सम्यतः इति उक्तं, जी ज्ञप् इत्यस्ति। इदानीं गुणः जायते, सार्वधातुकार्धधातुके इत्येवं गुणः। गुणे सति ज्ञपे अयादेशः, ज्ञपै जिज्ञपै किं भवति? अत्र एकारः, एकारस्य अयादेशः ज्ञपै इति जातम्। स जिज्ञपैष इणः परत्वात् शब्दं जिज्ञपैष ति इति रूपं भवति। धातुसंज्ञायां लटि तिपि शपि पररूपे जिज्ञपैषति इति रूपं, तदेव रूपमस्ति खलु, जिज्ञपैषति। आगच्छामि। जिज्ञपैषति इति रूपं सिद्धम्। अनन्तरं ज्ञप् इत्यत्र इडागमः यदा न जायते, नीवन्तर्ध इत्यादिना इडागमः विकल्पेन भवति इति खलु उक्तम्। इडागमः यदा न भवति ज्ञपि स इति वर्तते। जलादिः इदानीं सन्नस्ति, आप जप साधिः सन्नस्ति, आप जप पिरुधामि एवम् ईकारादेशो भवति। तत्र इदानीं कश्चन विचारो वर्तते। निच्चस्ति खलु, निच्चस्ति ज्ञपि इत्यत्र। ज्ञपि इत्येव धातुः ज्ञप् इ स इति वर्तते।
जलादिः सन्नस्ति अजन्तः धातुर्वर्तते अज्जनगमां सनि इत्येवं दीर्घः प्राप्तः अजन्तस्य धातोः बुभूषति इत्यादौ यथा अजन्तस्य धातोः दीर्घः स्यात् अस्तु जलादौ सनि इत्युक्तं तस्मात् ज्ञपीति अजन्तः तदा दीर्घः प्राप्तः एवं अनिडादि आर्धधातुकं वर्तते सनः इडागमो नास्ति नेरनटि इति निलोपोऽपि प्राप्तः तदा दीर्घे प्राप्ते परत्वान् निलोपः जायते परत्वान् निलोपः जायते उभयोरपि स्थितिः षष्ठस्य चतुर्थे पादे एव पूर्वं दीर्घः अनन्तरं निलोपः अस्ति नेरनिटि इति भवति एवञ्च निलोपे सति परत्वात् निलोपः भवति अतः अज्जनगमां सति दीर्घो नास्ति ज्ञप् इत्यस्ति इदानीं सकारादिः सन्प्रत्ययः वर्तते आप् जप् पिरुधामीति इत्यत्र सादौ सनि परतः एतेषां धातूनाम् ईकारादेशः भवति इति उक्तम् अचः ईकारादेशो भवति ज्ञप् इत्यत्र अच् मध्ये मध्यपाती अकारः तस्य ईकारादेशो भवति ततः किं जातं जीप् सा इत्यस्ति जीप् सा इति जातम् इदानीं जीप् इत्यस्य द्वित्वं सन्निमोहित सूत्रेण तदा जीप् जीप् स पूर्वोऽभ्यासः इत्येवम् अभ्याससंज्ञायां सत्याम् अलादिशेष इत्यादिषु प्राप्तेषु तदा उच्यते अत्र लोपोऽभ्यासस्य पूर्वस्मिन् दिने उक्तं सनिमीमाघुरभलभ शकपथ पदामचैः आप जप् त्रिधामि दम्भ इच्छा मुचो कर्मकस्य गुणो वा एतेषां चतुर्णां विषये अभ्यासस्य लोपः जायते इति एवञ्च अभ्यासलोपे सति ज्ञीप्स इत्यस्ति सनाद्यन्ता धातवः तिङादिषु कृतेषु ज्ञीप्सति इति रूपं भवति ज्ञीप्सति ज्ञीप्साञ्चकार ज्ञीप्सिता ज्ञीप्सिष्यति ज्ञीप्सतु अज्ञीप्सत् अनन्तरं अज्ञीप्सत् ज्ञीप्सेत् ज्ञीप्स्यात् अज्ञीप्सि अज्ञीप्सिष्यत् इत्येवं रूपाणि भवन्ति एतत् तदा अभावपक्षे तदपि मारणतोषनिशामनेषु ज्ञा इति पठितस्य ज्ञपमिच्छति चिरादौ पठितस्य स्वार्थिकनिजन्तस्य एतद्रूपं भवति मित्वात् ततः मारणादिभिन्ने अर्थे यः वर्तते धातुः ज्ञाधातुः तस्य अनन्तरं चुरादौ ज्ञानियोगे अन्यः धातुर्वर्तते जपपिच्च इति अस्ति स्वार्थिकनिजन्ते एव अन्यः वर्तते ज्ञानियोगे इति तस्यापि इदानीं मित्वं नास्ति घटादौ तत्र मारणादि मारणतोषणनिशामन भिन्ने अर्थे यः वर्तते घटादिः घटादौ वर्तते मारणतोषणनिशामनेषु ज्ञाधातु तदर्थे घटादौ वर्तते तदन्यः यः अस्ति भिन्ने अर्थे मारणाद्यर्थात् अन्यत्र यः ज्ञाधातुरस्ति तस्य एवं चुरादौ विद्यमानस्य ज्ञानियोगे इत्यस्य च मित्सं ज्ञा नास्ति तस्मात् तेषां ज्ञा इति धातोः निचि पुगागमे ज्ञाप् स इत्यवस्थायां मित्वं नास्ति इत्यतः ज्ञाप् इत्येव भवति ज्ञाप् इति यदा भवति तत्र सनीमन्तर्धभ्रश्च शिस्वजूर्णु भरज्ञपि सनाम् इत्युक्तं ज्ञप् इति न भवति ज्ञाप् इत्यस्य ग्रहणं नास्ति अतः इड् विकल्पो नास्ति इत्यं विडागमः भवति एवं आप ज्ञप्तिर्धामीति इत्येवम् ईकारादेशोऽपि न भवति इडागमः भवति इत्युक्ते सादिः सन् न लभ्यते किञ्च ज्ञप् इत्येव तत्र स्वीकृतं तस्मात् ज्ञाप् इत्यस्य ईकारादेशोऽपि नास्ति एवं ततः परस्य सनः इडागमनिषेधोऽपि नास्ति इडागमः विकल्पोऽपि नास्ति इडागमः अस्ति एवञ्च किं जातं ज्ञापि इसा
ज्ञापि इष इति जाते कोऽपि विशेषो नास्ति। ज्ञाप् इत्यस्य द्वित्वं ज्ञाप् ज्ञाप् इष। अत्र अज्जनगमांसनि इत्यस्य प्राप्तिस्तु नास्त्येव। जलादिः सन्प्रत्ययः नास्ति। तस्मात् ज्ञापि इष इत्यस्ति। ज्ञाप् ज्ञाप् इ इष। उत्तरखण्डे इदानीं गुणः भवति। पूर्वोऽभ्यास इत्यादि कार्येषु कृतेषु जि सन्न्यतः इति इत्वे जि ज्ञाप् इ इष। ज्ञापि इति निन्तस्य धातोः इदानीं गुणः ज्ञापे अयादेशः ज्ञापै इष। ज्ञापयिष इणः परत्वास्य जिज्ञापयिषति इति रूपं भवति इति विशेषः। जिज्ञापयिषति ज्ञीप्सति जिज्ञापयिषति इति रूपाणि सिद्धानि। तदेव लिखितम् अध्यनगमांसति इति दीर्घः परत्वान्निलोपेन बाध्यते इति उक्तम्। जिभिः पुगन्तो वित्संज्ञकः पकारान्तश्चौरादिगश्च इडभावे इकोझल्लिति कित्वान्न गुणः। इडभावपक्षे तत्र प्रश्नः मया न कृतः। ज्ञप् इ ज्ञपि इत्यस्ति सन् प्रत्ययः सनः इडागमो नास्ति इकोझल् इत्येवं किद्वद्भावो भवति इत्यतः दीप्सति इत्येव रूपम्। इडा गुणः नास्ति। अनन्तरम् अज्जन इति दीर्घः परत्वान्निलोपेन बाध्यते। आप् जिप् विधामीति ईत् दीप्सति जिज्ञपयिषति अमितस्तु जिज्ञापयिषति इति। अनन्तरमस्ति इतोपि एकः धातुः अवशिष्टो वर्तते। शनीवन्तर्धभ्रश्जदम्भुशिस्सृजोर्णुभरज्ञपि सनाम् इति एको धातुरवशिष्टः वर्तते। शनुदाने इति धातुर्वर्तते। सनितुमिच्छति सनितुमिच्छति इत्यर्थः। तत्र सन् धातुः तस्मात् सन् प्रत्ययः शनीवन्तर्धभ्रश्चदम्भुशिस्पृजोर्णभरज्ञपि सनाम् इत्येवम् इडागमः विकल्पेन भवति। इडागमः भवति चेत् इति प्रथमपक्षः अस्माकं विधिपक्षः। तस्मात् सन् इष इत्यस्ति। सन्निमो इति द्वित्वं। सन् सन् इष पूर्वोऽभ्यासः हलादिशेषः तदा सन्न्यतः इति त्वे सी सन् इ स इत्यस्ति। इदानीं सनः षत्वं भवति। सनः षत्वं षत्वे सति सी सन् इष इति जातम्। तत्र अभ्यासे इण्वर्णः वर्तते। ततः परस्य अयं क्षणुदाने इति खलु धातुः शोपदेशः धात्वादेशः इत्येवं सकारादेशः कृतः। तस्मादिदानीं सकार आदेशः सकारः अस्ति। अतः तस्य इणः परत्वेन आदेशप्रत्ययोः इति षत्वं प्राप्तम्। परन्तु कश्चन नियमः स्वीकृतः अस्ति अस्माभिः। स्तौतिन्योरेव षण्यभ्यास। अभ्यासेन परस्य सकारस्य षत्वं यदि भवति षभूते शनि यदि भवति अभ्यासेन परस्य सकारस्य षभूते शनि यदि षत्वं तर्हि स्तौतिन्योरेव नान्यस्य। तस्मादस्य व्यावृत्तिः जाता। अतः अभ्यासस्य इणः परस्य सकारस्य षत्वं न भवति। सिसनिषति इत्येव रूपं। तालव्यः सकार एव पठ्यते उभयत्र। सिसनिषति इति रूपम्। इत्येतत् इत्पक्षे। इडभावपक्षे तु कथं भवति? सन स इत्यस्ति। इकोझल् इत्यादिक हलन्ताच इत्यादीनां प्रवेशो नास्ति, इक् नास्ति। परन्तु झलादिः सन् लभ्यते। तदा एकं सूत्रं पठ्यते। सूत्रं पूर्वं पठितं जनसनखनां सैझलोः। जनसनखनां सैझलोः। जनसनखन जनि प्रादुर्भावे शनुदाने अनन्तरं खनु अवधारणे
एतेषां धातूनाम् आकारः अन्तादेशः स्यात् जलादौ सनि जलादौ इति च इति सूत्रार्थः। किमिति पुनरपि जनसनखनाम् एतेषां धातूनाम् आचः क्षम्यताम् आकारः अन्तादेशः स्यात् जलादौ सनि जलादौ इति च इत्यस्ति। अत्र जलादिः सन् अस्ति, तस्मात् आकारः अन्तादेशो भवति। आकारः अन्तादेशः इत्युक्ते कस्य स्थाने? नकारस्य स्थाने भवति। ततश्च सवर्णदीर्घे सा इति रूपम्। इदानीं द्वित्वं क्रियताम्। सन्निगोः इति सा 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 इत्यस्ति पूर्व अभ्यासकाले। तदा संज्ञतः इति इत्युक्ते सी सा सा इत्यस्ति। इदानीं कथं रूपं भवति? सनः षत्वं नास्ति, शभूतत्वं नास्ति सनः। अभ्यासे इन्नस्ति इनः परस्य सकारस्य षत्वम् इदानीं भवति। यतोहि शभूते सनि एव सः नियमः। सनः शभूतत्वं नास्ति, अतः सः नियमो नास्ति। एवञ्च स्त्री षा सा त्रिषा सती इति रूपं भवति। जनसनखनां सैजलोः इत्यात्वं स्त्रिषा सति स्तिसनिषति इति रूपद्वयं भवति। इदानीमस्ति तत्र सनीवन्तर्धभ्रश्चदम्बुशिष्पयोर्णफलज्ञपिधराम् इति सूत्रोपात्ताः सर्वेऽपि धातवः सम्पन्नाः। मध्ये सनधातोः समानः स्वरूपः कश्चन वर्तते, तनधातुः। तनुविस्तारे इति धातुर्वर्तते, तनितुमिच्छति इत्यर्थे। तनितुमिच्छति इत्यर्थे सन् प्रत्ययः भवति। धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सन् प्रत्ययविधायकं सूत्रं। तेन सूत्रेण सन् प्रत्यये सति तन् स इति स्थिते अयं धातुः सेट्। तदा एकेन वार्तिकेन इडागमः विकल्पेन विधीयते। तनिपति दरिद्रातेः सन इड्वा वाच्यः इत्यस्ति। तनिपति दरिद्रातेः तन्विस्तारे पतदृगतौ ततः दरिद्रा दुर्गतौ इत्येतेभ्यः धातुभ्यः परः यः सन् तस्य इडागमः विकल्पेन भवति। प्राप्तविभाषा एषा अयं सेट्। ततः तनो एवं तनिपदे इड्वा स्यात् इति उच्यते। इडागमः विकल्पेन भवति। इडागमः भवति चेत् आदौ भावपक्षः अस्माकं, तस्मात् तदा संज्ञकोः इति द्वित्वं। तन् तन् इस इत्यस्ति। इदानीं पूर्वाभ्यासः हलादिशेषः ह्रस्वः संज्ञतः अभ्यास इत्यस्य संज्ञतः ती तन् इस कोऽपि विशेषो नास्ति, इनः परस्य षत्वं तितनिषति इति रूपं भवति। इडागमः न भवति इति पक्षे, न भवति इति पक्षे किं भवति? तनोतेर्विभाषा। आत्मं जनसनखनां सैजलोः इत्येवम् आत्मं विधीयते। ततः परं तनोतेर्विभाषा इत्यस्ति। तनोतेः आकारः अन्तादेश क्षम्यताम् उपधायाः दीर्घः स्यात्। तनोतेर्विभाषा ततः परं नास्ति। जनसनखनां सैजलोः इत्यनन्तरं न एतत्, किन्तु षष्ठस्य चतुर्थपादे आदौ तलोपे पूर्वस्य दीर्घोणः इत्यतः दीर्घ इति वर्तते, नोपधायाः इत्यतः उपधायाः इति अनुवर्तते। तनोतेर्विभाषा। तनोतेः तनधातोः उपधायाः दीर्घः स्यात् विकल्पेन दीर्घः वा स्यात् इत्यस्ति। तदा दीर्घो भवति चेत् तान् इति अस्ति। तान् स तान् आन् स
सा इत्यस्ति। इदानीं पूर्वभ्यासः हलादिशेषः स्वः टितान् सा जल् वर्णः वर्तते पश्चापदान्तस्य जलि इत्येवम् अनुस्वारः भवति। टितांस टितांसति जनितुमिच्छति टितांसति इति एकं रूपम्। पक्षे पक्षे नाम यदा दीर्घो न भवति तनोतेर्विभाषा इत्युक्तत्वात् दीर्घो न भवति तदा तितनु स इत्यस्ति। तितंसति तितनिषति तितांसति तितंसति इति त्रीणि रूपाणि सम्पद्यन्ते। अनन्तरं तनिपति पति इत्यस्ति पतधातुः। पतधातोः कश्चन विशेषो वर्तते। पतितुम् इच्छति इति विग्रहः प्रदर्शयितुं शक्यते वा? पतितुम् इच्छति, को वा पतितुम् इच्छति? पतितुम् इच्छति इति विग्रहः तथा न युज्यते। कदाचित् तु कश्चिद्वा पतितुम् इच्छेत्, कोपं पतितुम् इच्छति, को वा पतितुम् इच्छति? यदा यस्य जीवनं न इष्टं कदाचित् पतितुम् इच्छेत् तत्र तथा वीरलेन प्रयोगः प्राचुर्येण तथा न उच्यते। तस्मात् पतधातुः सन् कदा वक्तव्यः? इच्छार्थे सन् तथा सम्यक् न कादाचित् कः सः। तर्हि कस्मिन्नर्थे? आशङ्कायां सन् वक्तव्यः इति वार्तिकं भाष्ये। आशङ्कायाम् आशङ्कायां सन् वक्तव्यः इति वार्तिकम्। आशङ्का इत्युक्ते शङ्का, उत्कट अन्यतरकोटिका शङ्का आशङ्का इति उच्यते। भवति अथवा न वा? आशङ्कायां सन् प्रत्ययो भवति। पतधातुरस्ति तत्र विग्रहः कथं प्रदर्शनीयः? पतितुम् इच्छति इति वक्तुं न शक्यते। शङ्कितपतनः इत्यर्थे शङ्कितपतनः इत्यर्थे विवक्षिते पतधातोः सन्प्रत्ययः वक्तव्यः। शङ्कितपतनः कूलं पिबति सति इति उदाह्रियते दीक्षितेः। कूलं पिबति सति भाष्ये कूलं पिबति सति कूलम् इति अचेतनस्यैव ग्रहणं कृतं तत्र। कूलं पिबति सति इति कूलस्य अचेतनत्वात् इच्छा न सम्भवति, इच्छा तु चेतनैव सम्भवति। तस्मात् अचेतनस्य उदाहरणं कृतं। कूलं पिबति सति यदा वृष्टिकाले नद्याम् अधिकं जलं भवति, शनैः जलस्य तत्र ओघः यदा भवति तदा कूलं पतेत् इति दृश्यते। तटस्थः तत् पश्यति कूलं पतेत् इति। तदा यदा शङ्का जायते कूलम् इदानीं पतिष्यति, पतनशङ्का यदा भवति तदा अयं प्रयोगः पिपतिष्यति इति। पतधातोः सन् प्रत्ययः। सन् प्रत्यये सति तस्य अयं सेट् धातुः तथापि तनिपति दरिद्रातेः सनः इड्वावाच्यः इत्यस्ति। तस्मात् इट् विकल्पेन भवति। यदा इट् भवति तदा तु रूपे विशेषो नास्ति। पिपतिषति पत् सन्निगोहदित्वं पत पत् इत इसा पपत् इत इसा। पूर्वोऽभ्यासकालादि ह्रस्वः अभ्यासे चर्चा संयतः इति इत्वे पीपत् इसा पिपतिषति कूलं पिपतिषति हि। बालः पिपतिषति बालः पिपतिषति चेतनेपि प्रयोगः कर्तुं शक्यते। यद् पतितुम् इच्छति इति अर्थः। यदा बालः आरम्भे चलनं न जानाति किञ्चित् पतति इव चलति, पतति इव चलति, तदा यः तटस्थः पश्यति ओ बालः पिपतिष्यति, तत्रापि प्रयोगः कर्तुं शक्यते। अचेतनेव प्रयोगः कर्तव्यः इति नास्ति। परन्तु अचेतनेपि सन् प्रत्ययः एतादृश अर्थे भवितुम् अर्हति इति अस्ति। अतः
पिपतिषति इति भवति। तत्र भाष्यकारैस्तु आशङ्कायां सन् वक्तव्यः इत्युक्त्वा अथवा इच्छा न सम्भवति खलु तस्मात् आशङ्कायाम् इत्युक्त्वा अग्रे भाष्यकारः कथयति सर्वस्य वा चेतनत्वात् इति कथयति, चेतनावत्वात् इति। सर्वस्य चेतनावत्वं कूलस्यापि चैतन्यमस्ति। वृक्षश्चेतनः, वृक्षः पिपतिषति, वृक्षोऽपि चेतनः। चेतने खलु इच्छा सम्भवति, कथं वृक्षादीनां चैतन्यं? चेतनम् इत्युक्ते चैतन्यं, तत्र चैतन्यम् अस्ति न वा इति आरोपितचैतन्यं तु वर्तते। चैतन्यं तादृशं नास्ति यथा युष्मदस्मत् शब्दाभ्यां चेतनस्य व्यवहारः, तद्वच्चैतन्यं तत्र नास्ति, किन्तु अनुद्भूतचैतन्यं वर्तते तत्र। तद् आरोपितचैतन्यं तु वर्तते, आरोपितचेतनत्वं वर्तते। तस्मात् सर्वस्य वा चेतनत्वात् इत्युक्ते आरोपितचैतन्यं वर्तते इत्यर्थः। तद् आश्रित्य सनः तत्र साधुत्वं भाष्यकारेण उच्यते। भवतु, यदा यदागमो न भवति तदा किं रूपम् इति द्रष्टव्यम्। पतसा इत्यस्ति, पतसा इति जलादिः सम्प्रत्ययः वर्तते। इदानीम् अन्यत् किमपि कार्यम् अस्ति। सनिमीमाघु इति एकं सूत्रं पठिष्यते अग्रे। एवम् एवम् सनिमीमाघु रभ लभ शकपथ पदामच इस् इत्यस्ति। यदि इतोपि एकम् उदाहरणं दत्तं श्वा मुमूर्षति इति अस्ति, तदनन्तरम् अहं स्वीकरिष्यामि। सनिमीमाघु रभ लभ शकपथ पदामच इस्। सनि सस्यार्धधातुके इत्यतः सी इति वर्तते, सि इति अन्वर्तते। सनि इत्यस्य विशेषणम्, अस्य सूत्रस्य अर्थः पूर्वमेव उक्तः, अतः पुनः न लिख्यते। सि सनि इति सादौ सनि परतः इत्यस्ति। मी मा घु रभ लभ शक पत पद एतेषाम् अचः इस् आदेशः भवति, इस् इति। तत्र मी इत्यनेन मी हिंसायाम्, अनन्तरं डुमी हिंसायां, मी हिंसायां, डुमी प्रक्षेपणे मी हिंसायां लिखामि, उच्चारणं न ज्ञायते अन्यथा। मीन् हिंसायाम् इति, डुमी प्रक्षेपणे इति अनुबन्धलोपः क्रियते। तदा किम् अवशिष्यते? मी इति। अत्र अनुबन्धलोपः क्रियते। तर्हि मी ग्रहणेन मि इत्यस्य कथं ग्रहणं? यदा सन् प्रत्ययः क्रियते अज्जनगमां सनि इत्येवं दीर्घः यदा जायते तदा मी इत्येव भवति खलु। अतः मी इत्यनेन अनयोः धातोः, नाम मी हिंसायाम् इति धातोः डुमी प्रक्षेपण इत्यस्य कृतदीर्घस्य ग्रहणं भवति। मा इत्युक्ते मा माने, माङ् माने, मेङ् माने, त्रयाणां धातूनां ग्रहणं भवति। मा माने इति धातुः आकारान्तः मा इत्येव अस्ति। मेङ् इत्यस्ति, मेङ् प्रणिधाने इति धातुः वर्तते, मयते इति। तस्यापि आर्धातुककक्षायाम् आदेश उपदेशेषति इत्येवम् एत्वं भवति। अशिति एज् विषये एषः क्षन्तव्यः, अशितिप्रत्यये विवक्षिते आत्वं भवति इति उक्तं। तस्मात् तस्यापि आ इति भवति, मा इति। माङ् इत्यत्रापि अनुबन्धलोपे मा इत्येव अस्ति। तस्मात् त्रयाणां धातूनां ग्रहणं, सनि मी मा। घु इत्युक्ते उपसंज्ञकधातूनां ग्रहणं। दो देङ्, दो दाण् देङ्, एते त्रयः धातवः सन्ति, एतेषाम् उपसंज्ञा भवति। ततः धेट् धाय्, धाय् धेट्। दारूपाः धारूपाश्च धातवः उपसंज्ञाः स्युः दाप् दैपौ विना इत्युक्तम्। तस्मात् एतेषां धातूनां ग्रहणं भवति घु इत्यनेन। मी मा घु रभ राभस्ये, अनन्तरं लभ दुलभश्प्राप्तौ,
मीमाघु राभ लभ शक शकलशक्तौ पत पतलगतौ पदगतौ एतेषां ग्रहणम् एतेषां धातूनां साधौ स्त्रीपरतः अचः इस्सादेशो भवति इति उच्यते तस्मात् प्रकृते सारिः सन्प्रत्ययः वर्तते अयं पतधातुः तस्मिन् सूत्रे वर्तते अतः इसादेशो भवति अचः पकारः अकारस्य स्थाने इस् ततः तु इत्यस्ति इदानीं किं जातं पीस् तु स इत्यस्ति झलादिः सम्प्रत्ययः वर्तते झल् अस्ति तस्मात् स्कोः संयोगाद्योरन्ते अत्र संयोगो वर्तते संयोगस्य आदौ सकारो वर्तते स्को झलिपरे यः संयोगः तस्य आद्योः स्कोः लोपः सकारस्य लोपः अत्र लोपे सति किम् अवशिष्टं टी तु स इत्यस्ति पित्स् स इति ततः सन्निगोः इति द्वित्वम् पित् पित् स पूर्वोऽभ्यासः अभ्याससंज्ञायां ततः पूर्वमुक्तम् अत्र लोपोऽभ्यासस्य सनिमीमा गुरप्लव इत्यारभ्य कुचो कर्मस्य गणो वा इत्यन्तं यत् कार्यं तद्विषये अभ्यासस्य लोपः स्यात् अभ्यासलोपः तदा इच्छति इति रूपं भवति पतितुमिच्छति क्षम्यताम् आशङ्कायाम् एतदुच्यते अथवा सर्वस्य वा चेतनत्वात् इत्युक्ते पतितुमिच्छति इति वा विग्रहः भवति तदा पिपतिषति इति एकं रूपं पिच्छति इति अपरं रूपं भवति इडभावपक्षे तत्र मध्ये श्वामुमूर्षति आशंसायां सन्वक्तव्यः इत्यस्ति श्वामुमूर्षति इति उदाहरणम् मृङ् प्राणत्यागे इति धातुर्वर्तते यथा पतितुम् इच्छति इति वक्तुं न शक्यते तद्वत् मर्तुम् इच्छति इत्यपि वक्तुं न शक्यते मर्तुम् इच्छति इत्यपि सामान्यतः वक्तुं न शक्यते कदाचित् कं तद् भवेत् मर्तुम् इच्छति इति परन्तु सामान्यतः मर्तुम् इच्छति इति न भवति अतः शङ्कितमरणः भवति इत्यर्थः विवक्षितः श्वा यदा इदानीं मरणं प्राप्स्यति श्वा इति यदा तटस्थः पश्यति शङ्कितमरणः सः इति जानाति तदा श्वा मुमूर्षति इति प्रयुङ्क्ते मृङ् धातोः सन् प्रत्ययः तत्र उदाहरणं दत्तम् इत्यतः मया रूपं प्रदर्शिते मृ स इदानीम् अयम् अनिट् धातुः तस्मात् इडागमो नास्ति किन्तु अध्यनगमां सनि इत्येवं दीर्घो वर्तते अजन्तः धातुः मृ इति जातम् इपोझल् इत्येवं किद्वद्भावः वर्तते गुणो नास्ति ततः उदोष्ठपूर्वस्य इत्येवम् ओष्ठ्यः पवर्गः अस्ति खलु मकारः उदोष्ठपूर्वस्य इत्येवम् उकारादेशो भवति तथा ऋकारस्य स्थाने उकारः इत्युक्ते रपरत्वं भवति मुर् इति जातं मुर् सा ततः द्वित्वं सन्निमोः मुर् मुर् सा पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः मु मुर् सा अलिजेति दीर्घः मुमूर्षा मुमूर्षा इणः परत्वाचत्वं मुमूर्ष मुमूर्ष ति इति भवति मुमूर्ष ति इति भवति मुमूर्षति किन्तु अरूपे तथा विशेषो नास्ति मुमूर्षति सुस्मूर्षति सुस्वूर्षति इत्यादि रूपाणि प्रदर्श्यन्ते किन्तु अत्र मूर्षतीति कथम् एका शङ्का वर्तते मुमूर्षति इति कथं यत् मृङ् प्राणत्यागे म्रियते इति रूपं भवति मृङ् प्राणत्यागे तत्र स्वभावतः एषः आत्मनेपदी ङित्वात् अमुदात्तगित आत्मनेपदी अतः तदुत्तरत्र यदा सन्प्रत्ययः क्रियते सन्नन्तात् किं भवति आत्मनेपदमेव भवति पूर्ववत् सनः इति सूत्रेण किन्तु तत्र शते शितः म्रियते लुङ्लिमोश्च पूर्ववत्सनः इत्यस्ति खलु तत्र त्रयोः सूत्रयोः
सनो न इति उच्यते। शदे स्थितः म्रियते लुङ्लिङ्गोश्च सनो न सनः आत्मनेपदं न भवति इति व्याख्यायते। तस्मात् तत्र पूर्ववत्सनः इति प्राप्ते सन्नन्तात् आत्मनेपदं न भवति इति उच्यते। अतः परस्मैपदं प्रयुक्तं मुमूर्षति इति विशेषः। तदुत्तरत्र शनैः सनिमीमाघु इत्यादि सूत्रे उपात्तानां धातूनां प्रक्रियाः पश्यामः। शनिमीमाघुरभलभशकपथपदामच येषाम् अचः इत्स्या साधु शनि अभ्यासलोपः स्कोर् इति सलोपः पित्सति। अनन्तरं तद् वार्तिके एकमस्ति खलु दरिद्राधातु तनिपति दरिद्रादिभ्यः सन इद्वा वाच्यः इत्यस्ति। दरिद्रा दुर्गतौ इति धातुर्वर्तते। दरिद्रा दुर्गा अनेका धातुः सेट्। सामान्यतः आकारान्ताः सर्वे धातवः अनिटः। अयं दरिद्रा धातुः आकारान्तश्चेदपि अनिटनासः तत्र दारिद्र्यं नास्ति इतो दारिद्र्यं नास्ति तस्य इडागमः भवति तस्य दरिद्रा इति अनेकात् खलु तस्मात् सेट् सन्प्रत्ययः क्रियते दरिद्रातुम् इच्छति तत्रापि क्लेशः दरिद्रातुम् इच्छति इति केवलं विग्रहः प्रदर्शनीयः को वा इच्छति दरिद्रातुम् इच्छति इत्यर्थे सन्प्रत्ययः तदा सनः इति प्राप्ते तनिपति दरिद्रातेः सनः इड्वा वाच्यः इति वार्तिकेन इडागमः विकल्पेन भवति। आदौ भवति इति पक्षः तदा किमपि नास्ति अत्र सन्न्यगोः इति द्वित्वं कर्तव्यं प्रथमस्य एकाच्भागस्य द्वित्वं कर्तव्यं। कः दर् इत्यस्ति दर् दर् इति अस्ति। पूर्वोऽभ्यासः हलादिशेषः अभ्यासे चर्चा इत्यादिषु कार्येषु कृते सन्नितः इति कार्ये कृते दि दरिद्रा इसा इत्यते। अनन्तरं तस्य दिदरिदृशति इति खलु वक्तव्यम्। आगच्छामि दिदरिदृशति इति आतो लोप इति च इति खलु वक्तव्यम्। आतो लोप इति च इत्येवम् आकारस्य लोपः कर्तव्यः अत्र न अजादेः किदितोः प्रयोः इत्युक्तम्। इडागमः अत्र परः अस्ति तस्मात् आकारस्य लोपः। दिदरिद्र इसा इडः परत्वात् सत्वं दिदरिदृश दिदरिदृशति इति इक्पक्षे रूपम्। इडभावपक्षे दरिद्रा सा इति वर्तते। तत्र अन्यः कोऽपि विशेषो नास्ति। पूर्ववत् द्वित्वं भवति द्वित्वे सति दिदरिद्रा सति इत्येव दिदरिद्रा सति दिदरिदृशति दिदरिद्रा सति रूपद्वयम्। अनन्तरं पूर्वं मया उक्तं मा धातुः अत्र किञ्चित् निवेदनं वर्तते। अवशिष्टाः धातवः अग्रिम अवधौ तेषां प्रक्रिया निरूप्यते। अद्य अत्रैव विरम्यते। पाठः अद्यतनः अत्रैव समाप्यते। अस्तु महोदय। अग्रिम अवधौ पश्यामः। सर्वत्रार्हन्ति शनैर्गुण्यैर्महाशिखरः दिवं रोस्तु यमानो त्रिगुणो विधर्विजयते तरा।